यज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानन्ताशनः उद्भवः शोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्तारहनो भुवः व्यवसायो व्यवस्थानः संस्थानस्थानतो ध्रुवः परभिः परमस्पष्टः सुष्ठः पुष्टः शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मवियुक्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः ऋतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षयः ऋतुः सुदर्शनः कालः परमेश्वी परिग्रहः उत्तिरसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः निस्तारस्थावरस्थानः प्रमाणं बीजमव्ययम् अर्थो नत्तो महाकोशो महाभोगो महाधनः अनिर्वीणस्थविष्टो भूर्धर्मयूपो महामखः नक्षत्रमेर्नक्षत्री क्षमः क्षामः समीहः यज्ञयुज्यो महेज्यस्य क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुधरः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववचो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सरसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विहाता कृतलक्षणः प्रहस्तिने निःसत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कवीरो भूरिदक्षिणः सोमपोमतः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो दाचारः पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरन्तात्मा महोदधिशयोऽन्तरः अजो महाभस्वाभाव्यो जिताविक्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्मृदशाध्यक्षो महाशूलकृता मार्गो नेयो नयोनयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मवियुक्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः ऋतुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षयः ऋतुः सुदर्शनः कालः परमेश्वी परिग्रहः उत्तिरसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः निस्तारस्थावरस्थानः प्रमाणं बीजमव्ययम् अर्थो नत्तो महाकोशो महाभोगो महाधनः अनिर्वीणस्थविष्टो भूर्धर्मयूपो महामखः नक्षत्रमेर्नक्षत्री क्षमः क्षामः समीहः यज्ञयुज्यो महेज्यस्य क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुधरः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववचो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सरसक्षरमक्षरम् अविज्ञाता सहस्रा
विहाकाकृतलक्षणः गभस्तिने निःसत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीरो भूरिदक्षिणः सोमपोमतः सोमः कुरुजित्कुरुसत्तमः विनयो जयः सत्यसन्धो दाचारस्तात्मतां पतिः जीवो विनयिता साक्षी मुकुन्दो नितविक्रमः अम्भो निहितन्तात्मा महोदधिशयोऽन्तरः अजो महाभस्वाहाव्यो जितानिष्ठः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशून्यः कृतात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधर श्रीधर श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वन्दश्यतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्निशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो नितविक्रमः कालनेमिहावीरः शूरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेज महोदरः महाचतुर्महायज्वा महायज्ञो महाहविः सव्यस्तवप्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजगस्तीर्थकरो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो नरः दर्पः दर्पदो धृतो दुर्धरोधापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिश्शताननः एको नैकः सभक्तः किं यत्तः पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गली वीरः विषमशून्यो धृताशीरचरश्चलः मानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधलो धन्यः सत्यमेधाधरः